अष्टकम् ओम श्रीमद्रामपदारविन्दमधुपश्रीमध्ववंशाधिपः सच्छिष्योडुगणोडुपश्रितजगद्गीर्वाणसत्पादपः अत्यर्थं मनसा कृताच्युतजपः पापान्धकारातपः श्रीमत्सद्गुरुराघवेन्द्रयतिराट्कुर्याद्ध्रुवं मङ्गलम् कर्मन्दीन्द्रसुधीन्द्रसद्गुरुकराम्भोजोद्भवः सन्ततम् प्राज्यध्यानवशीकृताखिलजगद्वास्तव्यलक्ष्मीधवः सच्छास्त्रातिविदूषकाखिलभृषावादीभकण्ठीरवः श्रीमत्सद्गुरुराघवेन्द्रयतिराट्कुर्याद्ध्रुवं मङ्गलम् सालङ्कारककाव्यनाटककलाकाणादपातञ्जलत्रय्यर्थस्मृतिजैमिनीयकविता सङ्गीतपारङ्गतः विप्रक्षत्रविडङ्घ्रिजातमुखरानेकप्रजासेवितः श्रीमत्सद्गुरुराघवेन्द्रयतिराट्कुर्याद्ध्रुवं मङ्गलम् रङ्गोत्तुङ्गतरङ्गमङ्गलकरश्रीतुङ्गभद्रातटप्रत्यस्थद्विजपुङ्गवालगलसन्मन्त्रालयाख्येपुरे नव्येन्द्रोपलनीलभव्यकरसद्वृन्दावनान्तर्गतः श्रीमत्सद्गुरुराघवेन्द्रयतिराट्कुर्याद्ध्रुवं मङ्गलम् विद्वद्राजशिरःकिरीटखचितानर्घ्योरुरत्नप्रभा रागाघौघः पादुकद्वगचरः पद्माक्षमालाधरः भास्वद्दण्डकमण्डलोज्ज्वलकरो रक्ताम्बराडम्बरः श्रीमत्सद्गुरुराघवेन्द्रयतिराट्कुर्याद्ध्रुवं मङ्गलम् यद्बृन्दावनसत्प्रदक्षिणनमस्कारभिषेकस्तुतिध्यानाराधनमृद्विलेपनमुखानेकोपचारान्सदा कारङ्कारमभिप्रयान्ति चतुरो लोकाः पुमर्थान्सदा श्रीमत्सद्गुरुराघवेन्द्रयतिराट्कुर्याद्ध्रुवं मङ्गलम् वेदव्यासमुनीशमध्वयतिराट्टीकार्यवाक्यामृतम् ज्ञात्वा ज्ञानमतं हलाहलसमं त्यक्त्वा समाख्याप्तरे सङ्ख्यावत्सुखदां दशोपनिषदां व्याख्यां समाख्यान्मुदा श्रीमत्सद्गुरुराघवेन्द्रगतिराट्कुर्याद्ध्रुवं मङ्गलम् श्रीमद्वैष्णवलोकजालकगुरुश्रीमत्परिव्राड्भरुः शास्त्रे देवगुरुश्रितामरतरुः प्रत्यूहगोत्रस्वरुः चेतोतीतशिरुस्तथाजितवरुः सत्सौख्यसम्पत्कुरुः श्रीमत्सद्गुरुराघवेन्द्रगतिराट्कुर्याद्ध्रुवं मङ्गलम् यः सन्ध्यास्वनिशङ्गुरोर्व्रतिपतेः सन्मङ्गलस्याष्टकम् सद्यः पापहरं स्वसेविदुषां भक्त्यैव बाभाषितम् भक्त्या वक्तिसुसम्पदं शुभपदं दीर्घाजुरारोग्यकम् कीर्तिं पुत्रकलत्र बान्धवसुहृन्मूर्तिः प्रजातिध्रुवम् इति श्रीमदप्पणाचार्यकृत श्रीराघवेन्द्रमङ्गलाष्टकम् हरिः ओम्। अथ श्रीराघवेन्द्रगुर्वष्टोत्तरशत